रक्तवर्णा सदृशा समस्तभक्तसुखदाराकिन्यर्धास्वरूपिणी देवता चतुर्वक्त्रमनोहरा వాకింగ్ చేస్తున్నారా? धनाम्बा गुह्यकाराढ्य कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्य शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीता नन्दिविद्या नटेश्वरी नित्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी हास्यप्रियालयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टि पापारण्यदवानला दौर्भाग्यतोलवातोलाचरद्वापरविप्रभा भाग्याब्धचन्द्रिका भक्तचित्तकीटिगणाघना योगपर्वतदण्डोली पुच्छदारुकुटारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डा सुरनिषोधिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री शुभगा त्र्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोमते जुतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया मादीमेरुनिलया मन्दारकुसुमप्रिया विराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिणी नस्त्यराज्यदूः त्रिपुरेशी जगत्सेना निश्चयपुण्या परात्परा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःखापरूपिणी कलानिधिः काव्यकला रसज्ञा रससेवतिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परं ज्योतिः परं धाम परमानं परात्परा आशास्तापाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतुर्धा मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सति ब्रह्माणे ब्रह्मजननी बहुरूपा भुजार्चिता प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविधस्ता वीरमाता वियत्वसूः मुकुन्दा मुक्तिर्लया मूलविग्रहरूपिणी भावज्ञा भवरोगज्ञे भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामा वैभवा वर्णरूपिणी जन्ममृत्युजरा तप्ता जनविश्रान्तिदायिनी सर्वोपनिषदुद्दिष्टा शान्त्यतीतकलात्मिका गम्भीरा गगनान्तस्था गर्विता कामलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा कार्यकारणनिर्मुक्ता कामकेलितरञ्जिता कलकलकताटङ्का लीला विग्रहधारिणी अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रिवर्गनिलया क्लिस्ता त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामसुधा श्रुतिः संसारपङ्कनिर्मग्ना समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वव्यासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीर्या नैष्कर्म्या नाथरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वादिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यामसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्थिता चैतन्याख्यसमाराध्या चैतन्यकुसुमप्रिया सतोदिता सदा दुष्टा करुणा नित्यपाटला दक्षिणा दक्षिणाराध्या धरस्मेन मुखाम्बुजा कौलिनी केवला नद्या कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती स्तुति संस्कृतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षि विरागिणी प्रगल्भा परमोदारा परमोदा मनोमयी सोमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेत पञ्चादिशायिनी पञ्चमे पञ्चभूतेशी पञ्चसंक्षोपचारिणी शाश्वती शाश्वतैश्वर्या सर्वदा शत्रुमोहिनी धराधरसुधा धर्मिणी धर्मवर्धिनी लोकाधारा। गुणातीता गुणातीता सर्वातीता शमात्मिका दण्डोग्रकुसुम प्रज्ञा बाला लीला विनोदिनी सुमङ्गले सुखकरे सुरेशाढ्या सुवासिनी सुवासिन्यर्चन प्रियता शोभना शुद्धमानसा विद्यदर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिदण्डेशी त्रिकोणाम्बा त्रिकोणगा अनगात्मचारित्र्या वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडत्वातीतरूपिणी।